च धेन्याय च नमस्य गत्याय च प्रवाह्याय च नमः गिरिण्याय च प्रपद्याय च नमः किंशिलाय च क्षयणाय च नमः प्रवर्धिने च पुरस्तये च नमो गोष्ठ्याय च हृद्याय च नमस्तव्याय च गेह्याय च नमः काट्याय च गह्वरेशाय च नमो प्रजल्याय च निवेश्याय च नमः पागुंसव्याय च रजस्याय च नमः शिष्याय च हर्याय च नमो लोक्याय च लोक्याय च नमो भूम्याय च सूर्याय च नमः पर्णाय च वर्णशद्याय च नमो पौरमाणाय च विघ्नते च नमः आख्यते च प्रख्यते च नमो वर्षितेभ्यो देवानां नमो वृक्षेभ्यो